रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हर्तु मे विदुः।